रुचाय ब्राह्मये रुचं ब्राह्मन् जनयन्तो देवा अग्रे तद्ब्रुवन् जस्त्वैवं ब्राह्मणो विद्यतस्य देवा अशन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण। हरिः ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्या मुतते नमः जाते रुद्र शिवातनूर घोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ता विचाकशीः जामिकुं गिरिसन्तहस्ते बिभर्खिस्तवे शिवाङ्गिरित्रतां कुरु माहि गुं सीहि पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्यो भिखक अहिश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गला जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुम्हेज ईमहे असौजोव सर्पति नीलग्रीवो विलोहितः उतैनं।